दशकम् 26 सुरदकथै राजा पुरासीत् सुरदाभिधानः स्वारोचिषे चैत्रकुलावतंसः मन्वन्तरे सत्यरतो वदान्यः सम्यक् प्रजापालनमात्रनिष्ठः वीरोऽपि दैवात् समरे सकोला विध्वंसिभिः शत्रुबलैर्जितः सन् त्यक्त्वा स्वराज्यं वनमेत्य शान्तं सुमेधसम्प्राप मुनिं शरण्यं तपोवनं निर्भयमावसन् दृच्छायाश्रितः शीतलवातपृत्तः स एकदा राज्यगृहादिचिन्तापर्याकुलः कञ्चिदपश्यदार्तं राजा तमूचे सुरतोऽस्मि नाम्ना जितोरिभिर्भ्रष्टविभूतिजालः गृहातिचिन्तामदितान्तरङ्गः कुतोऽसि कस्त्वं वद मां समस्तम् श्रुत्वेति स प्रत्यवदत् समाधिनामास्मि वैश्यो हृतसर्ववित्तः पत्नी सुदात्यै स्वगृहान्निरस्तः तथापि सोत्कण्ठमिमान् स्मरामि अनेन साकं सुरतो विनीतो मुनिं प्रणम्याह समाधिनामा गृहान्निरस्तोऽपि गृहातिचिन्तां करोति सोत्कण्ठमयं महर्षे ब्रह्मैव सत्यं परमद्वितीयं मिथ्या जगत् सर्वमिदं च जाने तथापि मां पादत एव राज्यगृहातिचिन्ता वद तस्य हेतुम् ऊचे तपस्वी शृणु भूपमाया सर्वस्य हेतुः सगुणा गुणा सा बन्धं च मोक्षं च करोति सैव सर्वेऽपि मायावशका भवन्ति ज्ञानं हरेरस्ति विदेश्च किन्तु क्वचित् कदाचिन्मिलितौ मितस्तौ विमोहितौ कस्त्वमरेणुकस्त्वम् एवं विवादं किल चक्रतु स्म ज्ञानं द्वितैकं त्वपरोक्षमन्यत् परोक्षमप्येतदवेहि राजन् आद्यं महेश्या कृपया विरक्त्या भक्त्या महत्सङ्गमतश्च लभ्यं य एतदाप्नोति स सर्वमुक्तो त्वेषश्च रागश्च न तस्य भूप ज्ञानं द्वितीयं खलु शास्त्रवाक्यविचारतो बुद्धिमतैव लभ्यं क्षमादिहीनो न च शास्त्रवाक्यविचारमात्रेण विमुक्तिमेति देव्या कटाक्षैर्लभते च भुक्तिं मुक्तिं च सा केवलभक्तिगम्या सम्पूज्यतां साकमनेन दुर्गां कृत्वा प्रसन्नां स्वहितं लभस्व श्रुत्वा मुनेर्वाक्यमुपौ महेशी त्वां पूजयामास तुरितभक्त्या वर्षद्वयान्ते भवतीं समीक्ष्य स्वप्ने सतोषावपि तावतृप्तौ दिदृक्षयज्जाग्रति चापि भक्तौ आचेरतुर्द्वौ कठिनव्रतानि वर्षत्रयान्ते सुमुखीं प्रसन्नां त्वां वीक्ष्य तौ तुष्टुवतु प्रहृष्टौ दैवात् समाधिस्त्वदनुग्रहेण लब्ध्वा परं ज्ञानमवापमुक्तिं भोगाविरक्तसुरतस्तु शीघ्रं निष्कण्टकं राज्यमवाप भूयः मन्वन्तरे भूपतिरष्टमे स सावर्णिनामा च मनुर्बभूव त्वं भुक्तिकामाय ददासि भोगं मुमुक्षवे संश्रुतिमोचनं च किञ्चिन्न पृच्छामि परं विमूढो नमामि ते पादसरोजयुग्मम् ॐ श्रीमात्रे नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते।